नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथा काव्यस्य षष्ठ विभागस्य विषये आलोचयामः। एतस्य लघुकथा काव्यस्य यदेव शीर्षकं वर्तते तस्य शीर्षकस्य नाम भवति कमलसदृशः कोमलो भव। तर्हि आगच्छन्तु तद्विषये आलोकपातं कुर्मः। कस्मिंश्चिदरण्ये एकः महात्मा कुटीरं निर्माय अतिष्ठत्। तस्य महात्मनः ख्यातिं श्रुत्वा तद्राज्यस्य राजा हस्तिनम् आरुह्य महात्मनः कुटीरं प्रति दर्शनार्थं समायातवान्। कुटीरमासाद्य हस्तिनः अवतीर्य महात्मानं नमस्कृत्य अपृच्छत्, भोः महात्मन्, अहम् एतस्य राज्यस्य राजा अस्मि। सुखार्थं मन्निकटे सर्वे पदार्थाः सन्ति, तथापि अहं सुखं नानुभवामि। न वा अनुभवितुं पारयामि। कृपया जीवने सुखप्राप्त्यर्थम् उपायं मह्यं त्वं वद इति। महात्मा अवोचत्, आदौ मह्यं काञ्चित् दक्षिणां देहि इति। एतत् श्रुत्वा राजा अवोचत्, भवन्तः मामेव आदिशन्तु, किम् अपेक्ष्यते इति। तदनु महात्मा अकथयत्, आदौ भवन्तः परिधापितवस्त्रं मां परिधापयन्तु। तदनु हस्तिनः उपरि उपविश्य मया सह आगच्छन्तु। राजा तथैवाकरोत्। ततः परं राजा महात्मानम् अपृच्छत्, महात्मन्, राजकीय वस्त्र परिधारण गजारोहणयोः सुखं कः अनुभवति। राजा अवोचत्, भवन्तः। पुनः महात्मा पृष्टवान्, यदि कस्यचित् कारणवशतः राजकीय वस्त्रहस्तिनोः कस्यापि यदि क्षतिः भविष्यति तर्हि कः दुःखमनुभविष्यति इति। राजा उदतरयत्, अहमेव दुःखी भविष्यामि। पुनः महात्मा पृष्टवान्, सुखं तु अहम् अनुभवामि, मत्कृते दुःखं
भवितव्यं खलु किन्तु त्वत्कृते दुःखं किमर्थं भवति इति। राजा उदतरयत् भवन्तः सुखमनुभवन्ति तत्तु सत्यमेव, परन्तु एतत् सर्वं मम भवति खलु। एतत् श्रुत्वा महात्मा अकथयत्, भोः राजन्, अहङ्कारः कदापि तुभ्यं सुखं न दातुं प्रभवेत्। मत्कृते राजवस्त्रहस्तिसुखादीनि कदापि भयं नुत्पादयिष्यन्ति। किमिति चेत् एतत् सर्वं मम इति नाहं चिन्तयामि। इत्थमेव भवन्तः राजवस्त्रहस्तिराजकीयपदार्थान् मम इति अनुक्त्वा ईश्वरप्रदत्तमिति यदा अनुभविष्यन्ति तत्क्षणे अहङ्कारस्य नाशो भविष्यति। अहङ्कारस्य नाशे सति ममत्वं न तिष्ठति। यदा ममत्वं न तिष्ठेत् तदा निश्चयरूपेण सुखमनुभविष्यन्ति। अस्मात् कमलपुष्पसदृशं मनः कोमलं करोति चेत् एतत् सर्वं संभविष्यति। एतन्निशम्य राजा महात्मनः चरणकमलयोः प्रणिपातम् अकरोत्। तस्मात् उच्यते पंके सन्नपि पंकजं सानन्दं क्रीडति। सुषमां प्रदत्तायां सत्यां सुषमा न्यूना न भवति। शिक्षा ममत्वभावना त्यज्या। इत्युक्ते अस्माकं मनसि यः अहङ्कारभावः विद्यते, ममत्वभावः विद्यते, तादृशं भावं यदि वयं त्यजामः तर्हि सुखम् एव अनुभविष्यामः इति एतस्याः कथायाः अयं भवति सारार्थः। अद्य एतावत्पर्यन्तं वयं षष्ठकथाम् एव श्रुतवन्तः। श्वः सप्तमकथाम् एव श्रोष्यामः। धन्यवादाः। नमो नमः।